ओम दहं भद्रं कर्णेय पुण्याम देवाः भद्रं विश्वेनां शरीरचक्रस्थिरैर्जैः स्पष्टदारं सत्संगके विशेषारं शोधारं आंचां ओम भारतीयतो नितः सनत्तक्षदति दुःखानि विश्वानावेव सिन्धुं दुरितात्यग्निं तामज्ञपत्नां तपसा स्वरन्तीं वैरोचनीं कर्णफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानद्यो अस्मान् स्वस्तिरति दुर्गाः उपमन्दिनाय तवत्तां सुकल्पमग्ने तत्तव पुरस्कोदीपयामसि यत्तेवन्निपरागस्याविष्टे तद्धेवापसवच्च समाभरन् मेदिनी देवी वसुन्धरा स्याद्यसतायने श्रीराम समुद्रवती सावित्री हनो देवी मह्यङ्गीं महोदरणी महोदरिष्टां देवमिते सुवीराः पयाजुष्य विषुद्धवति देवी त्वया ब्रह्मागतश्री उतत्वया पयाजुस्तच्चित्रं भिन्दते वसुसानो दिशस्तद्नविनो न मेदे मेदां मयित्रो ददातु मेदां देवी सरस्वती उपासितं भवदक्षमां यं मातय मे कुले मातरं पद्ममालिनी देवी मातरं प्रियं मातय मे कुले आद्रां पुष्टेन सुन्दरां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो भावहाम् आद्रां यक्षिणीं यक्ष्मीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो भावहाम् तां भवदक्षमां